स्वर्गादपी करियसी। मैं भारत भूमि हूँ, हाँ मैं इतनी विस्तारित व अखंड थी, यही मेरा वास्तविक स्वरूप है। युगो युगांतरों से मुझे टुकड़ों टुकड़ों में विभाजित किया गया, मेरे वीर सुपुत्रों ने सदा ही मेरा वास्तविक स्वरूप कायम रखने के लिए अपनी जान न्योछावर कर दी। ऐसा ही मेरा वीर सुपुत्र था सम्राट अशोक। सम्राट अशोक ने अपने शासनकाल के दौरान मुझे अखंडता, सुख शांति और समृद्धि से भर दिया था। सम्राट अशोक के राज्य में ही भारत भूमि में जनमानस के मन में संतोष व प्रसन्नता का भाव देखा गया। सम्राट अशोक ने मगध साम्राज्य को एक विशाल रूप दिया। उत्तर पश्चिम में गांधार, जिसे आज अफगानिस्तान कहा जाता है, से लेकर उत्तर में नेपाल, दक्षिण में कर्नाटक व आंध्र प्रदेश तथा पूर्व में बंगाल व पश्चिम में सौराष्ट्र तक मगध साम्राज्य की सीमा में आते थे। पाटलिपुत्र, आज का पटना शहर, मगध की राजधानी थी। सम्राट अशोक ने कलिंगा की युद्ध से हुई जैन धर्म की हानि से विरक्त होकर बुद्ध धर्म को अपना कर बाद में देश विदेश में बुद्ध धर्म का प्रचार किया। सम्राट अशोक से पूर्व राजा बिंदुसार ने अपने मगध साम्राज्य के गौरवशाली स्थान को बनाए रखा। विख्यात वैद्य जीवक बिंदुसार के राज दरबार में विशेष स्थान रखते थे। बिंदुसार का राजमहल प्रसिद्ध वास्तुशिल्प महागोविंद द्वारा बनवाया गया था। राजा बिंदुसार से पूर्व मेरे वीर सुपुत्र चंद्रगुप्त मौर्य ने अपनी मातृभूमि को विदेशी आक्रमणकारियों से बचाए रखा। मौर्य काल चंद्रगुप्त मौर्य के शासन का स्वर्ण काल। इस स्वर्ण काल में भारत के छोटे राज्यों को महाजनपद कहा जाता था। प्रमुख 16 महाजनपदों में से एक महाजनपद मगध था। मगध का सीमा क्षेत्र पूर्व में गया पटना, बिहार, बंगाल के कुछ राज्यों, पश्चिम में पंजाब तक, विंध्याचल पर्वत श्रृंखला के दक्षिणी भाग व दक्षिण के पठार तक विस्तृत था। तक्षशिला ज्ञान केंद्र के विख्यात छात्रों, प्रख्यात चिकित्सक जीवक, महान व्याकरण ज्ञाता पाणिनि एवं अंतर्राष्ट्रीय ख्याति प्राप्त महान वैद्य चरक को किसी परिचय की आवश्यकता ही नहीं। सुसंस्कृत शिक्षा प्रणाली के सर्वोत्तम केंद्र तक्षशिला ने भारत को धरोहर के रूप में एक से बढ़कर एक पुत्रों के रूप में आचार्य मुझे दिए। यह कार्य आगे भी जारी रह सकता था, किंतु अब यह तक्षशिला पाकिस्तान के सीमा क्षेत्र में आता है। मगध साम्राज्य के स्वर्ण काल में चंद्रगुप्त मौर्य ने मगध की सीमाओं का विस्तार किया। विख्यात आचार्यों का समावेश उनके राज दरबार में होता था। प्रजा के लिए अनेक सुविधाएं उन्होंने उपलब्ध कराई। धनानंद के समय रोजमर्रा की वस्तुओं पर जो कर था, वे सारे कर चंद्रगुप्त मौर्य ने हटाकर आम जनता को संतोष व प्रसन्नता प्रदान की। चंद्रगुप्त मौर्य ने 24 सालों तक शांतिपूर्व व गरिमा में शासन किया। चंद्रगुप्त मौर्य से पूर्व राजा धनानंद व उससे पूर्व राजा महापद्मनंद के राज्य में व्यभिचार व भ्रष्टाचार का बोलबाला था। राजा धनानंद के दरबार में सारे चाटुकार मंत्री व सेनापति थे, जो धनानंद को उसके कर्तव्य से दूर करते रहते थे। इस काल में मेरी प्रजा में असंतोष व्याप्त था। राजा धनानंद ने रोजमर्रा की वस्तुओं पर भी कर लगा रखा था। सारा धन वैभव राजकोष में जमा होता था। राजा अपने ही मनोरंजन में मग्न रहता था। हर तरफ चोर, लुटेरे, डाकुओं का राज चलता था। हालांकि राजा धनानंद के पास महाविशाल सेना थी। बाहरी राज्य धनानंद की सेना से आतंकित रहते थे, किंतु
प्रजा त्राही त्राही कर रही थी। ऐसी विकट परिस्थितियों में चंद्रगुप्त मौर्य ने मगध साम्राज्य को भ्रष्ट राजा धनानंद से मुक्त किया एवं मगध साम्राज्य का स्वर्णकाल आरंभ हुआ। किंतु यह सब करना क्या इतना आसान था? क्या अकेले चंद्रगुप्त मौर्य ने यह सब किया था या फिर इस सब के पीछे किसी कुशल व्यक्ति का दिमाग था? चलिए जानने के लिए देखते हैं आज की गाथा चाणक्य। लक्ष्मी चला लक्ष्मी चला प्राणा चले जीवित मंदिरे चला चले च संसारे धर्म एको ही निश्चल भारत वर्ष के इतिहास का एक गौरवशाली साम्राज्य मगध और मैं उस राज्य का महामात्य राक्षस विक्रम संवत सर 313 से 314 के बीच मैंने मेरे मगध साम्राज्य को कुशल राजनीति का संचालन करते हुए साथ ही भोग विलासिताओं में लिप्त देखा है। मैं महामात्य राक्षस कुशल कूटनीतिज्ञ व राजनीतिज्ञ कहलाया जाता था। सारा मगध साम्राज्य आसपास के जनपद व राज्य मुझसे आतंकित रहते थे। मगध साम्राज्य पर मेरा वर्चस्व था। ऐसा कोई कारण था जो महामात्य राक्षस कहे और कोई उसे ना कहने की हिम्मत करे? इतना प्रभुत्व होने के बावजूद काल चक्र के अनुसार कुछ घटनाएं इस तरह घटती चली गई कि परिस्थितियां मेरे हाथ से फिसलती चली गई। नास्ति मोह समो रिपुः नास्ति कोप समो वन्नी नास्ति कोप समो वन्नी नास्ति ज्ञानात् परम सुखम नास्ति ज्ञानात् परम सुखम शांति तुल्यम तपो नास्ति शांति तुल्यम तपो नास्ति न संतोषात् परम सुखम न संतोषात् परम सुखम न तृष्णया परो व्याधिर्न न तृष्णया परो व्याधिर्न च धर्मो दया परः च धर्मो दया परः शांति तुल्यं तपो नास्ति शांति तुल्यं तपो नास्ति न संतोषात् परम सुखम न संतोषात् परम सुखम सत्यं वद धर्मं चर स्वाध्यायाम् मा प्रमदः मातृदेवो भव पितृदेवो भव आचार्य देवो भव श्रद्धया देयम् अश्रद्धया अदेयम् श्रिया देयम् हिया देयम् भिया देयम् संविदा देयम् संविदा
भवान अत्र किं करोषि? गुरुदेव, भवान अवदत प्रथम पाठः अध्येत्वा त्वं खेलयतु। अहं संपूर्ण पुस्तकं पठामि, तदा अहं खेलयामि। विष्णु, अहं ज्ञातं त्वं सर्वविषयस्य अध्ययनं सम्यक्रीत्या करोषि, किन्तु गुरुणाम् आदेशस्य अवज्ञा कदापि न कुरु। भोः मित्र चनक, गृहे अस्ति? आगच्छतु मित्र, आगच्छतु, उपविशतु। उपविशतु भ्राता, अहं शीतलजलम् आनयामि। भोः, विष्णु अपि अत्र सति, भवतस्य अध्ययनं कीदृशा चलति? विष्णु, त्वं कानि विषयाः अध्ययसि? आर्यः, अहं ऋषिभारद्वाजः, आचार्य शंकराचार्यः, पाणिनि, पतञ्जलि, श्रुश्रुषु, शुक्राचार्यस्य च शास्त्राणि अध्यामि। शास्त्रे किम् अकथयत? राजान बुद्धिमान मंत्रिणां सह मंत्रणा कर्तुम् आवश्यक अस्ति। केवलः बुद्धिमान मंत्री ही राजान समुचितोपदेशाः कर्तुम् शक्नुवन्ति। न चाटुकारा एतानि सर्वे। उत्तम। मित्रचनकः, भवान वदत् विष्णुः पतञ्जलि योगशास्त्रः पाणिनि व्याकरणश्च अध्ययनं करोति। मित्रषट्कार, यत् सर्वे तत्त्ववेत्ता शास्त्रिणश्च भविष्यति, तदा राजनीतिज्ञः कः भविष्यति? केवल राजनीति अस्माकं समाजे परिवर्तनं करिष्यति। जलं स्वीकरोतु भ्राता। रक्षयतु, मां रक्षयतु। तव कः न गच्छति? राजानशालक पाञ्चालः। भोः, राजानशालकः अपि इदानीम् अत्याचारः कुर्वन्ति। युवती, निर्भयेन वदतु, स्वयं राजमन्त्री षट्कारः अत्र उपस्थित अस्ति। अहं कृषककन्या सुमती अस्मि। सम्राटेन अस्माकं भूमि बलेन हस्तगतं कृत्वा भूमिहीनं कृतम्। किन्तु अधिकतः क्षतिपूर्ति राशि अदत्तः स्म। न, सम्पूर्णतया एतत् सत्यं नास्ति। अस्माकं हस्ते तद्राशि न आगतवती स्म। किन्तु एतत् सत्यं नास्ति? केवल एतत् सत्यमस्ति षट्कार, केवल एतत् सत्यमस्ति। किन्तु शालक पाञ्चालः किमर्थं तव अनुगच्छति? सः दुष्ट, मां देहदासी कर्तुम् इच्छति। पश्यतु षट्कार, पश्यतु, धनानन्दस्य राज्यं विनाशस्य गति गच्छति। कुत्र अस्ति सा सुन्दरी? चलतु, चलतु। दुष्ट अत्याचारी, अहं कदापि भवान् सह न आगच्छामि। अस्तु, अहं बलप्रयोग करिष्यामि। दुष्टः, त्वं शीघ्रतया पलायनं करोतु, अन्यथा। न स्वामी, न, एतत् न कुरु। शालकः, त्वं शीघ्रतया आगच्छतु, अन्यथा। दुष्ट, तं लज्जा न आगच्छते। भोः, इदानीं ब्राह्मणस्य भार्य अपि उपदेश करोति। दुष्टः, त्वं शीघ्रतया दृष्टिगोचरः भवतु, अन्यथा। गच्छामि, गच्छामि, अवश्यमेव गच्छामि, किन्तु अहं वदिष्यामि। भोः धरित्री माता, कम्पितः भव, अहम् एतत् भ्रष्टराजे जीवितुं न इच्छामि। शान्तं भवतु चनकः, शान्तं भवतु। अहं स्वयं राजान समीपे सम्पूर्णवार्ता कथयिष्यामि। कस्य समीपे षट्कार, कस्य समीपे? यत्र स्वयमेव रक्षकश्च भक्षकः भवति, तत् समीपे? यत् समाजे
नारी अस्वस्थः नास्ति तदा समाज संस्कृतिश्च कीदृशः शेषः भविष्यति कीदृशः षट्कार कीदृशः किं भवति अत्र शालकेन मम आदेशेन एतत् सर्वं कृतम् किन्तु महाराज एतत् अनुचितः अस्ति राज्ञं किन्तु प्रमतुश्चादि नास्ति भोहो त्वं राजानम् उपदेशः करोषि चक्रवर्ती बुद्धिमान सम्राटं च राजाय किम् उचितनुचितः नृप्रस्य आदेश अन्तिमस्ति धनानन् अन्तिम आदेशः ईश्वरस्य अस्ति एषः अशिष्टब्राह्मणः कः अस्ति यत् शासकः स्वयं नैतिकनैतिकः न जानाति यत् स्वयम् असभ्यः अस्ति तं समीपे कीदृशः शिष्टाचार कीदृशः ब्राह्मण त्वं मर्यादा उल्लङ्घसि मर्यादा त्वम् उल्लङ्घसि धनानन् त्वम् एतद् राजसिंहासनः सत्ता च जलस्य बुद्बुदः मात्र अधिकारः नास्ति यद् राजा प्रजानाम् अधिकारं न रक्षयति तं राजानं जीवितस्य अधिकारः नास्ति यद् राजा प्रजानां भक्षकः भवति सः राजा विनश्यति ब्राह्मण त्वं जीवाय मर्यादयतु क्षम्यता महाराज किन्तु त्वम् अवश्य चिन्तयतु चिन्तनम् एतद् राजनेन चिन्तनम् अत्यक्तः यः राजा अभिमानी भवति प्रजानां शत्रुः भवति सः कीदृशः श्रेष्ठवान् असि तदा सः अवश्यमेव विनश्यति अवश्यमेव ब्राह्मणः सम्राटाय उपदेशः मा कुरु त्वं सम्राटस्य अपमानं करोषि इदानीं चिन्तनस्य आवश्यकता नास्ति पश्यतु षट्कार पश्यतु यस्य नेत्रे अज्ञानस्य नेत्रपटः अबध्नः तं समीपे कीदृशः विचारमन्थन करोषि कीदृश एतत् निरङ्कुश अत्याचारी शासकस्य राज्यं नष्टं भविष्यते एतत् ब्राह्मणस्य भविष्यवाणी अस्ति ब्राह्मणस्य भविष्यवाणी निर्धन ब्राह्मणः मह्यं राज्यं नष्टं करिष्यते तत्पूर्वम् अहम् एतत् ब्राह्मणाय नष्टं करोमि अहं ब्रह्महत्याय पापं न कर्तुं शक्नोमि किन्तु षट्कारः अहं खड्ग स्वीकरोतु न न महाराज क्षम्यतां क्षम्यताम् एतत् न करु अहं तुभ्यं चरणौ क्षमायाचनां करोमि प्रमिला एतम् अत्याचारी दुष्टस्य पुरतः मम प्राणस्य याचना मा कुरु सम्राटस्य आदेशः अस्ति एषः विद्रोही षट्कारः स्वकुटुम्बेन अन्धकुटे क्षिपतु ब्राह्मणाय अपि कारागृहे क्षिप ब्राह्मणस्य सम्पूर्णकुटुम्ब राज्यनिष्कासितं करोतु एतां सुन्दरी मह्यं रङ्गभवने प्रेषयतु स्वामी स्वामी प्रमिला अपने पुत्र को लेकर चिंतित थी अपने पति को वह मगध में खो चुकी थी पुत्र विष्णु को क्षति न पहुँचे इसलिए प्रमिला विष्णु को लेकर मगध के भ्रष्ट और अत्याचारी साम्राज्य से दूर एक शांत तथा सर्वोत्तम ज्ञान केंद्र तक्षशिला की ओर चल दी वहीं विष्णु बड़ा हुआ आचार्य न विश्वविद्यालय से शिक्षा ग्रहण पश्चात मह्यं मगध गन्तव्यस्य अनुमति अदत्तम् किन्तु विष्णु तक्षशिलायां विश्वविद्यालये त्यक्त्वा त्वं मगधे किमर्थं गन्तुम् इच्छसि आचार्य विश्वविद्यालयः युवाशक्त्यां केन्द्रः अस्ति
यत्र भावी युवकः भविष्यन्ति। यत्र विश्वविद्यालये छात्राणां कला, चिकित्सा, अर्थ च एतानि सर्वे विषयाणां ज्ञानं दत्त्वा मातृभूमिः प्रति कर्तव्यज्ञानमपि करिष्यते। किन्तु अद्य दिने विदेशयात्राणां हस्तक्षेपः विद्यालये भवति, तदा अस्माकं विद्यालये देशविदेशस्य गतिविधीनां केन्द्रः जातः। विष्णु, किं भवतां यवनानां दास्यतायाः भयः अस्ति? यत्र केवलं यवनदास्यतायां प्रश्नः नास्ति, यत्र प्रश्नः अस्ति समाजसंस्कृतिभ्यां च दास्यतायां। किं राजा यवनाभ्यां पराजितं कर्तुं सक्षमः अस्ति? खण्डखण्डायां विभक्तः अस्माकं भूमौ कश्चन अपि राज्ये यवनानां परास्ताय साहसं नास्ति। किन्तु अखण्डभारतेन यद् यवनेषु आक्रमणं कृतं तदा निश्चितविजयः भविष्यति। एतत् दूरगामी विचारः। किन्तु विष्णु, त्रिभ्यं राजनित्यं किमपि रुचि नासीत्? भवान् सत्यं वदसि आचार्य, मह्यं राजनित्यां रुचिः नास्ति। मातयाम् अहं वचनमपि अदत्त। तदा त्वं तस्य वचनस्य पालनं करोतु। अहं न विस्मरामि मम मातया मम पठनाय केन प्रकारेण सङ्घर्षम् अकृतम्। भवतः स्नातकः भवति, तदा मातयां कष्टस्य किञ्चित् निवारणम् अभवत्। अधुना मातयाम् इच्छाय सम्मानं करोतु। यदा सम्पूर्णमातृभूमिं सम्मानस्य प्रश्नः उपस्थितः अस्ति, तदा अहं केवलं मम मातया विषये कस्मिन् प्रकारे चिन्तयामि? तदा भवतः किं करोषि? मम पिता चनकस्य समान क्रांति। किन्तु एतत् मध्ये भवतां कः साहाय्यं करिष्यति? अहं शिष्यसिंहरन् सह समस्त आचार्यः विद्यालयस्य कुलपतिः अत्र एव आमन्त्रितम् अकृतम्। आचार्य, किन्तु तव मत किम् अस्ति? पश्यतु चाणक्य, व्यक्तिगतरूपेण आम् तव मतेन सहमत अस्मि। त्वम् एक राजनीत्या शिष्यः असि, अहमपि राजनीत्या अध्यापकः अस्मि। मम मतम् अस्ति किमपि विद्या ज्ञान च केवल पुस्तकरूपे मर्यादिता न भव, समाजसम्मिलितेषु अस्माकं ध्यानप्रयोज्यम् आवश्यकमस्ति। धन्यवादः आचार्य, तव एतत् कथनेन मह्यं बलम् अप्राप्यम्। विष्णु, विष्णु! प्रणाम आचार्य। विष्णु, त्वं कुलपतिः सह चर्चा करु, अहं विद्यालयस्य कार्यभाग अवलोकनाय गच्छामि। विष्णु, तं कीदृशदिशे गमयसि? विष्णु, एक अध्यापकस्य हस्ते लेखनी एवं शोभयते, शिक्षकानां कार्यः भावी युवकान् गुणी संस्कारयुक्तं ज्ञानी च कृत्वा तेभ्यम् उपजीविकानां प्राप्त्यर्थे सक्षमः करणीयः अस्ति। भवान् सत्यं कथयसि आचार्य, किन्तु किं सम्पूर्णराष्ट्रः विनाशस्य गर्ते गच्छत? तदा तं रक्षणाय एक शिक्षकस्य किमपि कर्तव्यं नास्ति? किम् एतत् शिक्षकस्य कर्तव्यम् अस्ति? एतत् राजनीतिज्ञानाम् उत्तरदायित्वम् अस्ति, शिक्षकानां नास्ति। शिक्षकस्य प्रथमं कर्तव्यं गौरवशाली राष्ट्रस्य निर्माणम् अस्ति। राष्ट्रः गौरवशाली तदा भविष्यते यदा तत्र जनाः जीवनमूल्यं परम्पराणां निर्वाह कर्तुं सक्षम भवति। यद् राष्ट्रस्य हृदये राष्ट्रस्य समाजसंस्कृतिश्च प्रति आत्मभावना नास्ति, तद् राष्ट्रस्य पराजयः निश्चित भविष्यते। एतत् आत्मीयताम् अभावे अस्माकं विद्यालय भय मानसिकदासतायाणां च केन्द्रः अभवत्। अध्यापकेषु रुचिः वेतनप्राप्त्यर्थे पर्यन्तं सीमितम् अभवत्। किन्तु राष्ट्रविद्यालये आर्थिकसहायं करोति,
तदा तस्य नीतिभ्याम् आलोचना किं राष्ट्रद्रोहः नास्ति। क्षम्यताम् आचार्य, सत्तायाम् आलोचनाः राष्ट्रद्रोहः कस्मिन् प्रकारे भवति? सत्ता राष्ट्र च दौ भिन्न भिन्नस्त। सत्ताया कार्यः उत्तम राजसञ्चालनम् अस्ति। राज्यस्य सञ्चालनः सर्वजनहिताय सर्वजनसुखाय एतत् सिद्धान्तः आवश्यकमस्ति। यदा सत्ता असफला भवति तदा समाजस्य कर्तव्यः नूतनसाम्राज्यनिर्माणं करणीयं नास्ति। आचार्य भवतं किं कथयसि? धन्य असि चाणक्य, अहम् एतद् विषये महर्षि पाणिनि चरक सुश्रुषु सर्वान् सह चर्चा अकृतं। कः सहमत अस्ति कः नास्ति, किन्तु तव निश्चितरूपेण तक्षशिलायां प्राप्त ज्ञानज्योतिन सम्पूर्णसंसाराय प्रज्वलितं करिष्यसि, एतद् मम विश्वासः अस्ति। आचार्य भवतस्य आशीर्वचनेन मम निश्चयः बहु दृढः भवति। गुप्तचराणां सूचनाः सत्येव अस्ति। ब्राह्मणः अस्माकं राज्ये निवसित्वा अस्माकम् अन्नं भक्षयित्वा राज्यविरोधातः कुचक्रं रचयिष्यसि। राजकुमार, अध्यापकः न तु कस्य राज्ये निवसति न तु कस्य अन्नं भक्षयति। एक ब्राह्मणः स्वसमर्थवान् अस्ति, तर्हि स्वेच्छेन धनवैभवान् धिक्कारयित्वा समाजराष्ट्रस्य कल्याणाय च ज्ञानदानस्य कार्यं करोति। एक ब्राह्मणस्य त्यागाय मा विस्मरा। अहंकारेण स्व अपराधाय माच्छादयतु। अविश्वासी राजपुत्र, त्वमपि दशीयवर्णानां कल्याणाय स्वमातृभूमिम् अहितं करिष्यसि। ततयवनाः अस्माकं समृद्धा भूमे सुवर्णा हर्तुम् आगच्छन्ति। तेषां दुष्टप्रयत्नेन आर्यं भूम्यं पतनं भविष्यते। चं त्वं छात्राणां स्व मिलित्वा राज्यपतनस्य कुचक्रं रचयसि। किं कुचक्रः? एतत् त्वं न वदसि, तव स्वार्थः वदति। निस्सन्देहः यवनाः त्वं किमपि प्रलोभनम् अदत्त। तुभ्यं भयं नास्ति। विद्यालयस्य कुलपति अधिकारेण आदेशः ददामि, त्वं विद्यालयं त्यक्त्वा शीघ्रमेव गच्छ। गच्छामि गच्छामि, किन्तु एतां दण्डयित्वा। राजकुमार, वयं कुचक्र अवश्य रचयिष्याव, किन्तु भवान् विरुद्धः न अपि तु यवनानां विरुद्धः। ते अस्माकं भूमि ज्ञानवैभवाच्च अपहर्तुम् आगच्छन्ति। अहं तक्षशिलानरेशाय सर्वं वदिष्यामि अवश्यमेव। त्वं शीघ्रतया गच्छतु अन्यथा। महाराजाय अहं वदिष्यामि विष्णु, त्वं स्वयोजनेषु कार्यं कुरु। किन्तु तव योजना किमस्ति विष्णु? भवान् ज्ञातं, विश्वविजयगमनं कृत्वा यवनाक्रान्तेन गान्धारपाञ्चालप्रदेशे च आक्रमणं कृतम्। पराजय पश्चात् मिलो बस एफिति मीते ना एंटीमीटो बिस्ती। एक अपराजित राजानं सहयत करोति तदसमानं। अधुना गांधार पांचालः च द्वौ राज्यौ अलक्ष्यस्य अधीनस्त। तदा इदानीं तेषु भारतभूमिं प्राविशाय कः अवरोधः करिष्यसि? अहं मगधपाटलिपुत्रे गत्वा धनानन्दाय एतत् कार्यकृते प्रेरयिष्यामि। पाटलिपुत्र, किन्तु तत्र त्वम् अपमानं अभवत्। मातृभूमिं विराट अपमानस्य समीपे व्यक्तिगत मान अपमानस्य कोऽपि महत्त्वं नास्ति। एकस्मिन् समये
एकमात्र मगध यवनानां प्रवेशाय अवरोधयिष्यति। तदा अहं पाटलिपुत्र धनानन्दस्य समीपे अवश्यमेव गमयिष्यामि। गुरुदेवः गुरुदेवः, भवतः मातायां स्वास्थ्यम् उत्तमं नास्ति, शीघ्रं चलतु शीघ्रम्। अम्बा माता माता, किम् अभवत्? पुत्र, अहं तुभ्यं राजनीतितः दूरे तिष्ठतु। एतत् वचनातः मुक्तं करोमि। माता माता, इदानीम् अहं सयोजनाय कार्याय मगधे अवश्यमेव गमिष्यामि। विष्णु अपनी माँ की वचन से मुक्त हो गया था। भारत की भव्यता से प्रभावित हो विदेशी शासक अलक्ष्य अपनी विशाल सेना के साथ भारत पर आक्रमण कर रहा था। उसने गांधार, कंबोज, पांचाल, कुरु जैसे राज्य को अपने अधीन कर लिया था। यहाँ तक कि कुरु जैसे शक्तिशाली राजा को भी अलक्ष्य हरा चुका था। विष्णु को अपने गुप्तचरों से यह सूचना मिली थी कि अलक्ष्य अब तक्षशिला व मगध पर आक्रमण करने की योजना बना रहा है। अपने मातृभूमि के प्रति कर्तव्य निभाने के लिए, उसे बचाने के लिए विष्णु ने शक्तिशाली मगध साम्राज्य के शासक धनानंद से मिलने की ठानी। मगध एक शक्तिशाली साम्राज्य था एवं कठिन परिस्थितियों से निपटने में सक्षम था, किंतु राजनीति इस तरह करवट बदलेगी कौन जानता था। ब्राह्मण, यद्यपि त्वया अस्माकं मनोरंजन सभा भंगः कृतं, तद्यपि भवान् वचने श्रुत्वा अहं बहु प्रसन्न अभवत्। वदतु, भवान् किं दक्षिणा इच्छसि? सम्राट, एतत् समये मनोरंजन दक्षिणां च नास्ति। एतस्मिन् समये भारतभूमिं स्थिति बहु विचित्रः अभवत्। समस्तार्यभूमिं पांचालः, कुरुगांधारः, विराटः, कौसल्यादि राज्ये खंडखंडे विभक्तः सन्ति। तत्र राजा ते द्यूटक्रीडाः आखेटकः मनोरंजनक्रियायै लिप्तः अभवत् स्म। समाजः द्वौ विभागे खण्डः अभवतः। एकविभागे तपोवने आचार्यः, द्वितीयविभागे राजवंशस्तः। परिस्थितिं प्रजाः अपि
राजनीतिं प्रति उदासीनः अभवत्। ब्राह्मणः व्याख्यानं न ददातु, स्वप्रयोजनं वदतु, महाराजस्य समीपे समयः नास्ति। सेनापति भागुरायणः ब्राह्मणाय तं स्व अभिप्रायस्य अवसरः ददातु। वदतु ब्राह्मणः, वदतु। महाराजः अलक्ष्येन गांधारराज्ये आक्रमणं कृत्वा पाञ्चालनरेशपर्वतेश्वरा पराजित्वा तं स्वसामन्तम् अकृतम् स्म। अधुना एव तस्य कुदृष्टि समस्तः आर्यभूमिम् अस्ति। यत् सः मगधे आक्रमणं करिष्यते तदा सः नष्टं भविष्यते। युनानि दस्यु मगधस्य शक्त्याः परिचयः नास्ति। अत्र केवल मगधस्य प्रश्नः नास्ति महाराजः। हिमालयातः समुद्रापर्यन्तं समस्तभारतभूमिं रक्षायामस्ति। एतस्मिन् समये मगधः एकमेव राज्यः अस्ति यद् यवनैः पराजितः करिष्यते। किन्तु भवान् इदानीम् अपि स्वपरिचयं न अदत्तम्। भवान् कः असि? अहम् एतत् भूमिं निवासी अस्मि। किन्तु तक्षशिलायाम् अध्ययन अध्यापनस्य कार्यं करोमि। तत्र शास्त्र अध्यापयामि। तक्षशिला? किन्तु तक्षशिलायाम् अधुना यवनानां राज्यम् अस्ति। आम्, सम्राटः एताः यवना क्रान्ता अस्माकं महान् शिक्षाकेन्द्रे हस्तक्षेपाः कुर्वन्ति। अस्माकं देवभाषया त्यक्त्वा तस्य यूनानी भाषायां प्रसारयति। अस्माकं ज्ञानसंस्कृतेः नष्टं कुर्वन्ति। तदा मगधस्य किं हानि भवति ब्राह्मण? विश्वविजयः आरम्भयित्वा यवना आक्रान्ता एकस्मिन् दिने मगधे अपि आक्रमणं करिष्यते। सः शक्तिशाली भविष्यति। तत्पूर्वं तस्य विनाशं मगधस्य समस्त आर्यभूमिं च हितम् अस्ति। ब्राह्मण, भवता सम्राटाय निरर्थकयुद्धाय प्रेरयसि। निर्बलस्य उचितसमये मर्दनं राजनीति अस्ति। एतत् मध्ये भवतस्य किं स्वार्थः अस्ति ब्राह्मण? भारतभूमिम् आगमिष्यत भविष्यकालेन आपत्ति दूरीकृत्वा भारताय एकं सम्पूर्णा समृद्धा सांस्कृतिक भूमि करणीय, एतत् मम अभिलाषा अस्ति। किन्तु सम्राटः, किम् एतत् सम्भवः नास्ति? यत् समानम् अस्माकं गुप्तचराः तक्षशिलायां सन्ति, तत् समानं यवनैः अस्माकं योजनानां माहिती प्राप्त्यर्थे एतौ प्रेषितः। विभूषणं मौनं पण्डितानां मूर्खो हि शोभते तावत् यावत् किञ्चिन्न भाषते। राजपुरोहितः सम्राटाय भ्रमितः मा कुरु। भोः, त्वं चिन्तयसि सम्राटाय किमपि निगतं? पश्यतु सम्राट्, ब्राह्मणेन भवतस्य बुद्धिमतां प्रश्नचिह्नं कृतम्। कदा कदा राजा अन्तःपुरे मगनः जात तदा राजस्य बहिस्थितिम् अज्ञातः जातः। ब्राह्मणः, अहं चिन्तयामि अस्माकं राज्यमन्त्री सत्यं कथयति। भवान् किं वदसि सम्राटः? भवतस्य कीर्ति अहम् अशृणुत। तदर्थे यवनानां विनाशाय अहम् अत्र आगच्छामि। अहं स्वनीति ज्ञानेन च तव हितमिच्छामि। यवनानां गुप्तचराः एतत् असम्भवः। यत् त्वं गुप्तचरः नास्ति तद् युद्धराजनीतिं वार्ता त्यक्त्वा त्वं कति दक्षिणा इच्छसि? केवलः एतद् वदतु। मम धनः ज्ञानः अस्ति च यद् मम ज्ञाने शक्तिः असि तद् अस्माकं पोषणकर्ता सम्राटः अहं स्वयमेव निर्माणं करिष्यामि। भोः, एक सामान्य ब्राह्मणः एतद् अभिमानः च? ब्राह्मणः कदापि साधारण नास्ति धनानन्द।
प्रलय निर्माणं च दौ अपि तस्य हस्ते अस्ति। सम्राटः यदा एषः गुप्तचरः अस्ति स्वयमेव एतत् न वदिष्यति। सम्राटः भवतः अस्माकम् अन्नदाता अस्ति, आवां सत्यमेतश्च वदिष्यतः। तव मूलनिवासः कुत्र अस्ति ब्राह्मणः? सम्राटः अहं मगधस्य निवासी अस्मि। तदा अत्र तुभ्यं कः कः जना जानाति? न कः अपि न जानाति सम्राटः। सम्राटः यस्य असत्यं दृष्टिगोचरः आगतः, एषः अवदत् एषः पाटलिपुत्रस्य निवासी अस्ति। तर्हि कः अपि तं न जानाति? ब्राह्मणस्य परिचयः तस्य ज्ञानः अस्ति, नामः नास्ति। भो हो, ब्राह्मणाय तस्य पितुः नाम अपि न ज्ञातम्। तदा स्वमातया पृच्छयित्वा वदतु। दुष्ट अत्याचारी व्यभिचारी धनानन्दः, अहं तुभ्यम् अन्धकारे लिप्तः भविष्यकालस्य ज्ञानं करणीय अत्र आगच्छामि। किन्तु तव चाटुकारः तं राज्यं पतनस्य गर्ते शिपिशन्ति। ब्राह्मण जीवाय मर्यादयतु। अहं विष्णुगुप्त चाणक्य, यदि अहं पिता चनक माता प्रमिलायां च पुत्र अस्मि, तदा मह्यं शिखा उद्घाटयित्वा प्रतिज्ञा करोमि यत् पर्यन्तं नन्दवंशस्य विनाशयित्वा नूतन साम्राज्य न स्थापयिष्यामि, तत् पर्यन्तम् अहं मह्यं शिखां न बध्निष्यामि। अहं प्रतिज्ञा करोमि एतत् सिंहासने उचित राजानं चुनुत्वा तस्य हस्ते तव यवनानाम् अपि च विनाशयित्वा अखण्ड भारतस्य निर्माणं करिष्यामि। विष्णु के स्वाभिमान को ठेस पहुँचे थे, किंतु वह स्वयं ही अपने शिष्य सिंघम के साथ मिलकर अपनी मातृभूमि की रक्षा व संस्कृति की धरोहर को बचाने के कार्य में जुट गए। सिंघम और चाणक्य की गुप्त मंत्रणा अपना असर दिखा रही थी। चाणक्य भली भांति जानता था कि बुद्धि के साथ साथ बल की भी आवश्यकता होगी। शासन से प्रताड़ित लोगों को सिंघम व चाणक्य ने संगठित करना शुरू कर दिया। चाणक्य ने ठान लिया था कि जो राजा धनानंद व मगध का शत्रु वही चाणक्य का मित्र है। त्वया आदेशानुसारं संपूर्ण व्यवस्था अभवत् आचार्यः। बहु शीघ्रतेन अभवत् सिंघ्रम। पाटलिपुत्रे एतानि सर्वसम्भव अस्ति आचार्य। पाटलिपुत्रस्य सम्पूर्ण राज्य प्रशासनः च भ्रष्टः अभवत्। धनं दत्त्वा अहं परिचयपत्रं कृत्वा निवासस्य व्यवस्था अपि अकृतम्। श्मशानभूमिं समीपे कः अपि न आगच्छते। गुरुदेव, एतत् स्थानं गुप्तमन्त्रणां कृते उचितः अस्ति। उत्तम, अति उत्तम। सिंघ्रं, भवान् मम प्रिय उत्तम शिष्य असि। इदानीम् आवाभ्यां बहु कार्याणि सन्ति। नन्दस्य शत्रुभ्यः अन्वेषणं कृत्वा ताः सम्मिलितं करिष्यावः। रिपुस्य रिपुः अस्माकं मित्र। भवतः कः अस्ति ब्रह्मराक्षसः? राक्षसः? आम्, अहं ब्रह्मराक्षसः अस्मि। अहम् अत्र
अर्थनानन्दस्य प्रतीक्षा करोमि। एकस्मिन् दिने सः अत्र अवश्यमेव आगमिष्यति। अवश्यं। किन्तु भवन्तौ अत्र किं कुरुतः? एतस्य स्वरः किञ्चित् अस्मिन् पूर्वकाले अशृणोत् स्म। ब्रह्मपुरुषः, किं भवान् आर्यषट्कारः असि? कः षट्कारः? षट्कारः अन्धकुटे अमृतः, यत् तेन पुत्रान् भीषणाग्नेः अदग्धयत अपश्यत स्म। तदा भवतः आर्यषट्कारः एवम् असि। आर्य, मह्यं पश्यतु, अहं विष्णु अस्मि। विष्णु, भवतस्य परममित्र आचार्य चनकस्य पुत्रः। अहमपि धनानन्दस्य विनाशम् इच्छामि। विष्णु, विष्णु, एतस्य अर्थः आवां द्वौ अपि समानमार्गस्य पथिकः स्तः। न आर्य, अन्तरः असि। भवतः व्यक्तिगत प्रतिशोध इच्छसि। अहं राष्ट्रहिते नन्दविनाशः इच्छामि। भवतस्य प्रतिशोधे मह्यं प्रतिशोधः अपि सम्मिलितं कुरु। गुरुदेवः, किन्तु वयं तस्य विनाशं कीदृशः करिष्यावः? अहम् एकः उपायं वदामि। एतस्मिन् समये महामात्यराक्षसः भागुरायनश्च परस्परां रिपुः अभवतः। रिपुः? अपि तु किमर्थम्? राक्षसेन सेनापतिमधिकाराः नूनम् अकृतं च। सैन्यानां धने अपि क्षयः अकृतं। तदर्थे सेनामनोबलस्य क्षयः अभवन्तः। तदा विद्रोहस्य अवस्था उपस्थितः जातः। किन्तु एतानि सर्वे भवतां कीदृशः ज्ञातम् आर्यः? भागुरायनस्य सैनिकाः निशिदिने एतानि सर्वे वार्तालापं कुर्वन्ति। तदा अहम् अशृणोत्। किन्तु भागुरायण, किमर्थं विद्रोहं करिष्यसि? सत्यमस्ति, किन्तु यद्विद्रोहः भविष्यति तदा तस्य सैन्याः सक्रियः अपि न करिष्यति। एतत् उत्तम समाचारः अस्ति। सिंग्रम, अतिशीघ्रतया एकः वीरयोद्धानां दलनिर्माणं कुरु। अहं तत्परः अस्मि गुरुदेव। किन्तु तानि वीरयोद्धा अहं कुत्र अन्वेषयामि? कुत्र? एतस्मिन् समये मगधराज्ये तीव्र असन्तोषः जातः। धनानन्दस्य राज्यः तत् वृद्धवटवृक्षस्य समानम् अस्ति, यद् बहिर्मुखेन सुघ्राणः दृश्यते किन्तु अन्तस्तः क्षीणः जातः। सत्यमस्ति विष्णु, राज्ये असन्तोषाः सन्ति। वाणिज्यः, दरिद्राः, कृषकः, मन्त्री, नारी, एतानि सर्वे। आर्य, भवतां समीपे बहु समाचारः सन्ति। विष्णु, अत्र सर्वे मां चाण्डालः मन्यते। तदा सैनिकः अत्र उपविश्य सर्वविषयस्य वार्तालापं कुर्वन्ति। धन्यवादः आचार्य, एतानि सर्वे समाचारेण अस्मभ्यं बहु सहायः भविष्यति। गुरुदेवः, किं वयं गुप्तचराणाम् एकः समूहः निर्माणं करिष्यावः? न सिंग्रम, इदानीम् अस्माकं समीपे समयः नास्ति। किन्तु राज्ञस्य गुप्तचरैः धनं दत्त्वा सूचनां प्राप्यते। गुरुदेवः, एतत् कार्याय बहु धनस्य आवश्यकता अस्ति। धन? वीरयुवकः, धनस्य चिन्ता मा कुरु। आमात्यरूपेण अर्जितः धनः मम भग्नभवने सुरक्षितः अस्ति। विष्णु, विष्णु, त्वम् एतानि धनस्य प्रयोगः
एतत् निरंकुश राजाय नष्टं करणीयं कुरु। धन्यवाद आचार्य, भवान अस्माभ्यं देवदूत रूपेण मेलयत्। न न, मम जीवनस्य एकमात्र उद्देश्य अस्ति प्रतिहिंसा, प्रतिशोध, प्रतिशोध। इदानीम् एतत् समयः व्यक्तिगत प्रतिशोध हिंसा च नास्ति, अपि तु जनजीवनस्य नवनिर्माणस्य अखण्डराज्यनिर्माणस्य च अस्ति। प्रणामाचार्य। आश्वस्त भव भगिनी। अद्यतः दशदिनपश्चात् अमावस्यायां रात्रे ही धनानन्दस्य जन्मदिवसे शोभायात्रा राजप्रासादतः राज्यसभापर्यन्तं गमिष्यन्ति। तत्र राजा जनाः उपहाराः ददिष्यन्ति। किं विश्वस्तसमाचारः असि भगिनी? आम् आचार्य, पूर्णतः विश्वस्त अस्ति। अमात्यराक्षसेन महाराजाय सह गुप्तमन्त्रणायां सुनिश्चिताः। धन्यवादः भगिनी। धन्यवादः किमर्थम्? आचार्यः, एतद् मम कर्तव्यः अस्ति। एकः व्याभिचारितः राज्याय मुक्तं करणीयस्य कर्तव्य। नारी तस्य अस्मितायाम् अपमानाय कदापि न विस्मृष्यति, कदापि न। एषा कः असि आचार्य? धनानन्दस्य अत्याचारेण पीडितः एका नारी, यः वर्तमानकाले धनानन्दस्य शयनकक्षे व्यजनं धर्तुं कारयन्ति। अद्भुतः विष्णुः, तव गुप्तचराः धनानन्दस्य शयनकक्षापर्यन्तमपि आगच्छत्। सफलः भव विष्णु। मम उद्देशः न आर्य, समस्तभारतभूम्याः उद्देशः। सफलः भव। अमावस्याः रात्रिम् आर्यभूमिं नूतनसूर्योदयः उदिशति, यस्य तेजेन नूतनः नैतिकयुगस्य च निर्माणं भविष्यति। धूर्तधनानन्दः आचार्यचनक माता प्रमिलायाः च पुत्रः विष्णुगुप्तस्य शिखाबध्नस्य समयः समीपे आगच्छत। एतस्मिन् अमावस्यायां रात्रि तं जीवनस्य इदानीम् अन्तिमरात्रि अस्ति। मैं महाअमात्य राक्षस अपने आप को एक कुशल कूटनीतिज्ञ समझता रहा, किंतु चाणक्य ने कुछ ऐसी कूटनीति खेली कि मैं और भागुरायन मगध में ना रह सके। सेठ चंदन दास की बंद हवेली से लेकर राजमार्ग तक सुरंग बनाई गई, ताकि इस बीच चाणक्य व उसके क्रांतिकारी साथी मिलकर धनानंद को शोभा यात्रा के बीच घेर सके। चाणक्य ने मुझे दिग्भ्रमित कर दिया था। सारी परिस्थितियाँ चाणक्य के अनुकूल थी और मगध की जनता क्रांति के लिए सज्ज थी। सम्राट धनानंद ¡Gracias!
निबंधकाः प्रस्तुतः करोतु। दुर्भाग्यः, पश्यतु धनानन्दः, अद्य तव न्यायः स्वर्णमण्डितः राज्यसभे नास्ति, अपि तु एतत् जनसामान्यां सदृशः भविष्यति। अभियोगपत्रः? कीदृशः अभियोगपत्रः? अधुना एवम् अहं जीवितः अस्मि। अद्य एव पर्यन्तं मगधसिंहासनः अपि रिक्तः अस्ति, तदा कः मम अभियोगः करिष्यति? तव न्यायः अहं करिष्यामि, अहम्। भोः, सप्तवर्षे अन्धकुटे आसीत्, सः मम न्यायः करिष्यसि? अथवा दरिद्रचणकः पुत्र विष्णुगुप्तः, सः मम न्यायः करिष्यसि? काचे मणिः मनो काचो, येषाम् विद्धिः प्रवर्तते, न तेषाम् सन्निधौ भृत्यो नाम मात्रापि तिष्ठति। भो प्रजाजनः, किं न्याय इतिहासे एकः अभियुक्ताय स्वन्यायाधीश चित्वा स्वन्याय करणीयं स्वतन्त्रता अमेलयत? किन्तु अहं विष्णुगुप्त चाणक्य त्वम् एतत् अनुमति ददामि। अत्र विविधानि स्थानस्य जनाः सन्ति, ततस्य एकः न्यायाधीशः चिनुतु। न न विष्णु गुरुदेवः, एतत् किं वदसि भवान्? सिंहं मगधस्य प्रजाजनानाम् उपरि भारतभूमिं न्याय च मम पूर्णतया विश्वासः अस्ति। केवल न्यायः पर्याप्तं नास्ति, न्यायः दृश्यमेव आवश्यकम् अस्ति। अहं न इच्छामि इतिहासे लिखिष्यति चाणक्येन छलेन बन्धकधनानन्दाय न्यायवञ्चितः अकृतमः। अभियोगः प्रस्तुतं करोतु। मगधसम्राटः महानन्दस्य पौत्र, मगधस्य वर्तमानसम्राटः धनानन्दस्य च प्रथम अभियोगः प्रस्तुत। अहं षट्कारः धनानन्दस्य अमात्यमन्त्री आसीत्। यद् अहं तस्य कुनीतिं दुराचारस्य च विरोधः कृतं, तदा एतेन मह्यं सप्तपुत्राः सह अन्धकुटे अक्षिपयन्त। मम सप्तपुत्राः बुभुक्षितेन शोकविलापेन प्राणम् अत्यजन्त। यत् तं मृत्युदण्डः ददिष्यति तद्वदतु आम्, यद् न तथा वदतु न। वदतु प्रजाः, वदतु। आम् आम् आम्। द्वितीयाभियोगः। अहं कृषककन्या सुमती अस्मि। धनानन्देन अस्माकं भूमि बलेन गृहीत्वा भूमिहीनम् अकृतम्। यद् अहं प्रतिकारः अकरोतः, तदा तेन मां सह कुकृत्यम् अकृतम्। एतद् दुःखेन मम मातापितुः च आत्मघातः अकृतः स्म। मम अनुजः गृहविहीनः अभवतः। यत् तं मृत्युदण्डः ददिष्यति तद्वदतु आम्, यद् न तदा वदतु न। वदतु प्रजा, वदतु। आम् आम् आम्। प्रजाजनः, एकः अभियोगी अहमपि अस्मि। एषः क्रूरधनानन्देन मम ब्रह्मवृत्तिम् अवरोधयत। विस्तारवादी रिपुः आक्रान्तस्य नीतिम् अवदामि, तत्पश्चातपि एषः तस्य राजविलासे अलिप्तः। तस्य मोदस्य पुरतः तेन राजसुरक्षायाम् अक्षम्य अकर्तव्यदक्षता अकृतम्। यः राष्ट्रद्रोहमस्ति, तदा एतत् राष्ट्रद्रोहं तं यद् मृत्युदण्ड ददाति तथा वदतु आम् वा न। आम् आम् आम्। आम् वदतु धनानन्द, त्वत् न्यायमेलयत् वा न? तव न्यायः
कः अपि क्रांतिकारिम न अकृतम् एतत् भारत भूमिं प्रजाजनाः अकृतवन्तः ज्ञातम् अहम् सम्यकरित्या ज्ञातम् दरिद्रचणकपुत्र एतत् सर्वं तव कूटनीतिमस्ति त्वं स्वयमेव एतद् सिंहासने विराजमानयितुम् इच्छसि निर्बुद्धः धनानन्दः तव तर्कः अत्रापि विफलः अभवत् भो एकः अध्यापकाय सत्तायां किं रुचि सत्ता ज्ञानस्य दासी अस्ति किन्तु दुष्टसत्ता आसक्तः चाटुकारः भवन्ति तत्समान् चाटुकारः राजान कुमार्गे प्रेषयिष्यन्ति अधुना मगधसिंहासनस्य उत्तराधिकारी आदिवासी शूद्रयुवकः सिंहं भविष्यति एतत् किं वदसि गुरुदेवः एष शूद्रयुवकः एतत् पवित्रसिंहासने विराजयिष्यति दुर्बुद्धिधनानन्दः यत्तं स्वपरम्परा संस्कृतियां च किञ्चित् अपि ज्ञानः आसीत् तदा त्वम् एतत् समानं न हसिष्यसि अस्माकं पूर्वजः वर्णव्यवस्थायां निर्माणं कर्मस्य आधारेण अकृतम् एकः चाण्डालसमानं जीवनयापयति सः ब्राह्मणपुत्र अपि चाण्डालः अस्ति तथा एकः यः हीनः तस्य मातृभूमिं रक्षणाय प्राणस्य आहुतिं कृते तत्परः असि सः एकः शूद्रयुवकः अपि क्षत्रिय एव अस्ति समीचीनं तदा किम् अस्ति एतद् भावी सम्राटस्य मातापितुः नाम पितुः नाम न जानामि किन्तु तस्य मातया नाम मूरा अस्ति अहं बाल्यावस्थातः तं युद्धराजनीतिं शिक्षां प्रददामि गुरुदेवः भवान् दशवर्षातः मगधस्य सम्राटः पदहेतुः मह्यम् अध्यापयसि एतस्य कल्पना अपि मह्यं नास्ति न गुरुदेवः न अहं सम्राटपदाय अयोग्य अस्मि सिंहं शिष्यस्य योग्यतायाः निर्णय स्वयम् अध्यापकः करोति अवधानेन शृणु सिंहं अहं स्नेहवशभावुकतयाः च तं राजा न करिष्यामि त्वम् एतत् योग्यः असि अद्यतः मगधस्य नूतनसम्राटः सिंहरामः भविष्यति तस्य नूतननामः असि चन्द्रगुप्तः एषः तस्य मातया नामेन प्रचलिष्यति चन्द्रगुप्तमौर्य किम् एक पुत्रः तस्य मातयः नामेन प्रचलिष्यति दुर्बुद्धिधनानन्दः तुभ्यम् अस्माकं परम्परायाः किञ्चित् अतिज्ञानः नास्ति अस्माकं संस्कृते नारी पूजनीया अस्ति त्वत्कृते नारी केवलः उपभोग्य अस्ति यत्र नार्यस्तु पूज्यते तत्र रमन्ते देवताः जयतु सम्राट चन्द्रगुप्त मौर्य जयतु सम्राट चन्द्रगुप्त मौर्य जयतु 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 वदतु धनानन्दः स्व अभियोगस्य पक्षे किमपि वदिष्यसि न अहम् अभियोग स्वीकरोमि किन्तु अहं वनं गत्वा सन्न्यासः गृहीतुम् इच्छामि धनानन्दाय मुक्तं करोतु एतस्य वनगमनस्य प्रबन्धः करोतु न विष्णु न प्रतिशोधः आर्यषट्कारः व्याकुलः न भवतु धनानन्दः तस्य अग्रिमसम्पूर्णजीवनः मृत्युस्य भये यापयिष्यति चिन्ता मा कुरु धनानन्दः इदानीं मम प्रतिज्ञा पूर्णः अभवत् तदा अधुना अहं मह्यं शिखा बध्नामि
इदानीं त्वं मगधस्य साम्राज्यं पश्यतु। सत्ता, धनः, यशः, वैभवः च एतानि सर्वे क्षणभङ्गुरः सन्ति। त्वचा अस्ति केवलः जनकल्याणः। अहं जानामि चन्द्रगुप्तः, राष्ट्र भविष्यति तत् समानं नष्टमपि भवति पुनश्च भविष्यति। किन्तु प्रजानां सुखदुःखे राजाय हितम् अस्ति। चन्द्रगुप्तः, इदानीं त्वं साम्राज्यं पश्यतु। मह्यं मम शास्त्रलेखनाय राजनीतितः अवकाशः ददातु। आचार्य चाणक्य जयतु, जयतु। आचार्य चाणक्य जयतु, जयतु। आचार्य चाणक्य जयतु, जयतु। ये सारी घटनाएं मेरे खिलाफ जाती रही और मैं अपने ही वर्चस्व के नशे में मदमस्त था और किसी ने मुझे मेरे ही हाथों की कठपुतली बना दिया था। मैं अपने घमंड में चूर था। जब तक वस्तु स्थिति का भान होता तब तक बहुत देर हो चुकी थी। चाणक्य एक कुशल कूटनीतिज्ञ व राजनीतिज्ञ के रूप में उभर कर सामने आ चुका था। अर्थशास्त्र, कूटनीति व राजनीति शास्त्र का प्रणेता चाणक्य नीति से जन जन के मन तक पहुंचता रहा। चाणक्य ने मुझे भी मेरी जिम्मेदारी से अवगत कराया। चंद्रगुप्त के साथ मिलकर कुशल राज्य संचालन के लिए प्रेरित किया। जन जन में राष्ट्रभक्ति की ज्योति प्रज्वलित रखने के लिए आज तुम्हें फिर तुम्हारी मातृभूमि पुकार रही है। चाणक्य, चाणक्य।